Sri Adi Shankaracharya's Atmabodha. Verses 21 to 40. Dehendriya gunan karman amale sachidatmani adyasyanti avivekena gagane neelatadivat ajnanat manasopadhehe kartritvadini chatmani kalpyante ambugate chandre chalanadi yathambhasah ragecha sukha dukhadi buddhau satyam pravartate shushuptau nasti tannase tasmat buddhestu natmanah prakashorkasya toyasya shaityamagner yatoshnata swabhava sachida nitya nirmalatatmanah atmanah sachidam sacha buddher vrittiriti dvayam samyojya chavivekena janamiti pravartate atmano vikriya nasti buddher buddho na jatviti जीवः सर्वमलं ज्ञात्वा ज्ञाता दृष्टेति मुह्यति रज्जु सर्पवदात्मानं जीवो ज्ञात्वा भयं वहेत् नाहं जीवः परात्मेति ज्ञातश्चेत् निर्भयो भवेत् आत्म अवभासयत्येको बुद्ध्यादीनि इन्द्रियाण्यपि दीपो घटादिवत् स्वात्मा जडैस्तैर्न अवभास्यते स्वबोधे नान्यबोधेच्छा बोधरूपतयात्मनः न दीपस्यान्य दीपेच्छा यथा स्वात्मप्रकाशने निषिध्य निखिलोपाधीन् नेति नेति इति वाक्यतः विद्यादैक्यं महावाक्यैर् जीवात्मपरमात्मनोः आविद्यकं शरीरादि दृश्यं बुद्बुदवक्षरं एतत् विलक्षणं विद्यात् अहं ब्रह्मेति निर्मलम् देहान्यवात् न मे जन्म जरा कार्ष्यलयादयः शब्दादिविषयैः संगो निरीन्द्रियतया न च अमनस्त्वाद् न मे दुःख राग द्वेष भयादयः अप्राणो हि अमना हि शुभ्रः इत्यादि श्रुतिशासनात् निर्गुणो निष्क्रियो नित्यो निर्विकल्पो निरञ्जनः निर्विकारो निराकारो नित्यमुक्तोऽस्मि निर्मलः अहम् आकाशवत् सर्वं बहिरन्तर्गतोच्युतः सदा सर्वसमशुद्धो निस्सङ्गो निर्मलो अचलः नित्यशुद्धविमुक्तैकम् अखण्डम् आनन्दम् अद्वयं सत्यं ज्ञानम् अनन्तं यत्परं ब्रह्माहमेव तत् एवं निरन्तराभ्यस्ता ब्रह्मैवास्मि इति वासना हरति अविद्या विक्षेपान् रोगानिव रसायनम् विविक्तदेश आसीनो विरागो विजितेन्द्रियः भावयेत् एकम् आत्मानं तम् अनन्तम् अनन्य धीहि आत्मन्येव अखिलं दृश्यं प्रविलाप्य धिया सुधीः भावयेत् एकम् आत्मानं निर्मल आकाशवत् सदा रूपवर्णादिकं सर्वं विहाय परमार्थवित् परिपूर्ण चिदानन्द स्वरूपेण अवतिष्ठते।